नमस्सर्वेभ्यः सुस्सायं च। अद्य अलङ्कारेषु आदौ उत्प्रेक्षालङ्कारं पठामः। सम्भावना स्यादुत्प्रेक्षा वस्तु हेतुफलात्मना उक्तानुक्तास्पदाद्यत्र सिद्धासिद्धास्पदे परे। सम्भावना उत्प्रेक्षा स्यात्। उत्कटैकतरकोटिकः संशयः सम्भावना इति केचित्। उत्प्रेक्षा त्रिविधा: वस्तुत्प्रेक्षा, हेतुत्प्रेक्षा, फलोत्प्रेक्षा चेति। वस्तुनः कस्यचित् वस्त्वन्तरतादात्म्यसम्भावना वस्तुत्प्रेक्षा। अहेतोः हेतुभावेन सम्भावना हेतुत्प्रेक्षा। अफलस्य फलत्वेन सम्भावना फलोत्प्रेक्षा। अत्र त्रिविधायाम् उत्प्रेक्षायां वस्तुत्प्रेक्षा उक्तास्पदा उक्तविषया, अनुक्तास्पदा अनुक्तविषया इति द्विविधा। परं हेतुफलोत्प्रेक्षे सिद्धविषया असिद्धविषया चेति प्रत्येकं द्विविधे। तथा च षड्विधा। आदौ उत्प्रेक्षा त्रिविधा: वस्तु हेतु फलरूपेण। वस्तु पुनः द्विविधा: उक्तविषया अनुक्तविषया। हेतु पुनः द्विविधा: सिद्धविषया असिद्धविषया। पुनः फलम् अपि फलोत्प्रेक्षा अपि द्विधा विभज्यते: सिद्धविषया असिद्धविषया चेति। एवं षट्प्रकारका उत्प्रेक्षा। उक्तविषया वस्तुत्प्रेक्षा: धूमस्तोमं तमश्शङ्गे कोगीविरहसुष्मणाम् इति उदाहरणम्। तमः अन्धकारः कोकीनां चक्रवाकाङ्गनानां विरहसुष्मणां विरहाग्नीनां धूमपटलं शङ्गे तर्कयामि इत्यत्र रात्रौ प्रवर्धमानम् अन्धकारात्मकं वस्तु कोकीविरहाग्नीनां धूमपटलत्वेन वस्त्वात्मना उत्प्रेक्ष्यते। तमः धूमस्तोमं शङ्गे इति तमसः विषयस्य उक्तत्वात् उक्तविषया वस्तुत्प्रेक्षा। शङ्गे इति उत्प्रेक्षा द्योतकः शब्दः। एवं मन्ये, ध्रुवं, प्रायः, नूनम्, इव इत्यादयः अपि उत्प्रेक्षाद्योतकाः इति प्रसिद्धाः सन्ति। नो चेत् इति वयम् अस्माभिः ज्ञातव्याः। मन्ये, शङ्गे, ध्रुवं, प्रायः, नूनम्, इव शब्दादयः उत्प्रेक्षाद्योतकाः सन्ति। अनुक्तविषया वस्तुत्प्रेक्षा: लिम्बतीव तमोऽङ्गानि वर्षतीवाञ्जनं नभः। तमः अर्थात् अन्धकारः अङ्गानि लिम्बति इव, अङ्गानां लेपनं करोति इव इत्येकम् उदाहरणम्। नभः आकाशः अञ्जनं वर्षति इव इत्यपरम् उदाहरणम्। उभयत्रापि तमसः व्यापनं विषयः स च नोक्तः। तस्य च तमोव्यापनस्य सकलवस्तुसान्द्रमलिनीकरणेन निमित्तेन तमः कर्तृकलेपने तादात्म्यं, नभः कर्तृकाञ्चनवर्षणतादात्म्यं च उत्प्रेक्ष्येते इति अनुक्तविषया वस्तुस्वरूपोत्प्रेक्षा। अत्र इव शब्दः सम्भावनाद्योतकः। सिद्धविषया हेतुत्प्रेक्षा: रक्तौ तवाङ्घ्रि मृदुलौ भुवि विक्षेपणाध्रुवम्। तव मृदुलौ अङ्घ्रि चरणौ भुवि विक्षेपणात् सञ्चरणात्
सञ्चारात् हेतोः रक्तौ लोहितौ ध्रुवम् इत्यत्र भुवि विक्षेपणं पादयोः रक्तत्वस्य हेतुत्वेन उत्प्रेक्ष्यते। पादयोः रक्तत्वस्य स्वतः सिद्धत्वात् विक्षेपणं न हेतुः, तथापि तस्य हेतुत्वसम्भावनात् हेतुत्प्रेक्षा। अत्र विक्षेपणं विषयः स च सिद्धः, तस्मिन् हेतुत्वं हेतुतादात्म्यम् उत्प्रेक्ष्यते इति सिद्धविषया हेतुत्प्रेक्षा। असिद्धविषया हेतुत्प्रेक्षा त्वन्मुखाभीच्छया नूनं पद्मैर्वैरायते शशि। शशि अर्थात् चन्द्रः तव मुखस्य या आभा सौन्दर्यं तल्लिप्सया पद्मैः सह वैरं करोति इत्यत्र चन्द्रपद्मयोः विरोधे स्वाभाविके अपि तन्वीमुखकान्तिलाभे च हेतुत्वेन उत्प्रेक्ष्यते। चन्द्रस्य कान्तामुखकान्तिलिप्सायाः अप्रसिद्धत्व असिद्धविषया हेतुत्प्रेक्षा। सिद्धविषया फलोत्प्रेक्षा। मध्यः किं कुचयोर्धृत्ये बद्धः कनकदामभिः। हे कान्ते, मध्यः अवलग्नभागः कुचयोः धृत्ये धारणाय कनकदामभिः बद्धः किम् इत्यत्र कनकदामबन्धत्वेन अध्यवसितस्य वलित्रयवेष्टनस्य कुजधारणार्थत्वम् उत्प्रेक्ष्यते। मध्यः स्वयमेव कुजौ धरति, न तु कनकदामबन्धत्वेन अध्यवसितवलित्रयवेष्टनबलात्। तथा च कुजधारणं कनकदामबन्धस्य फलत्वेन उत्प्रेक्षितमिति फलोत्प्रेक्षा। कुजधारणस्य सिद्धत्वाच्च सिद्धविषया। असिद्धविषया फलोत्प्रेक्षा। प्रायोज्यं त्वत्पदेनैक्यं प्राप्तुं तो ये तपस्यति इति। अत्र पद्मस्य जले अवस्थानं जलवासतपस्त्वेन अध्यवस्य तत्तपसः फलम् उत्प्रेक्ष्यते। हे कान्ते, प्रायः अब्जं तव पादेन ऐक्यं प्राप्तुं तो ये तपस्यति उदवास तपः करोति इत्यत्र पद्मस्य जाले स्वाभाविकम् अवस्थानं तपस्त्वेन अध्यवसितं कामिनीपाद सायुज्यप्राप्त्यर्थम् इति पदसायुज्यप्राप्तेः उदवासतपः फलत्वम् उत्प्रेक्ष्यते। कामिनीचरणसायुज्यप्राप्तेः च असिद्धत्वेन असिद्धविषयफलोत्प्रेक्षा। अनन्तरं समासोक्तिं पठामः। समासोक्तिपरिस्फूर्तिप्रस्तुते प्रस्तुतस्य चेत् अयमैन्द्रीमुखं पश्य रक्तश्चुम्बति चन्द्रमाः। प्रस्तुते प्रस्तुतवृत्तान्ते वर्ण्यमाने विशेषणसाम्यात् अप्रस्तुतस्य अप्रस्तुतवृत्तान्तस्यापि परिस्फूर्तिः प्रतीतिः चेत् समासोक्तिरलङ्कारः भवति। अर्थान्तरन्यासालङ्कारः। उक्तिरर्थान्तरन्यासः स्यात् सामान्यविशेषयोः। सामान्यविशेषयोः उक्तिः अर्थान्तरन्यासः। तयोः च एकं प्रस्तुतम् अपरम् अप्रस्तुतम्। अर्थान्तरन्यासः द्विविधः।
विशेषे प्रस्तुते तेन सह अप्रस्तुतसामान्यस्य न्यासः एकः अर्थान्तरन्यासः। सामान्ये प्रस्तुते तेन सह विशेषस्य न्यासः द्वितीयः। सामान्येन विशेषसमर्थनरूपस्य अर्थान्तरन्यासस्य उदाहरणं हनुमानब्धिमतरत् दुष्करं किं महात्मना। अत्र हनुमानब्धिं समुद्रम् अतरत् इति विशेषः महात्मनां दुष्करं किम् इति सामान्येन समर्थ्यते। विशेषेण सामान्यसमर्थनरूपस्य अर्थान्तरन्यासस्य उदाहरणमस्ति गुणवद्वस्तु संसर्गात् याति स्वल्पोऽपि गौरवं पुष्पमालानुषङ्गेन सूत्रं शिरसि धार्यते इति। स्वल्पः अपि निकृष्टः अपि गुणवत् वस्तुसम्बन्धात् गौरवं याति अर्थात् प्राप्नोति। पुष्पमालायाः अनुषङ्गेन सम्पर्केण वा सूत्रं तन्तुः शिरसि धार्यते इत्यत्र निर्गुणस्य गुणवत् सम्पर्कात् गौरवप्राप्तिरूपं सामान्यं प्रस्तुतम्। तन्तोः पुष्पमाला सम्बन्धेन शिरसा वहनरूपगौरवप्राप्तिरूपेण अप्रस्तुतविशेषेण समर्थितमिति अर्थान्तरन्यासलक्षणसमन्वयः। काव्यलिङ्गम् समर्थनीयस्यार्थस्य काव्यलिङ्गं समर्थनम्। जितोऽसि मन्दकन्दर्प मच्चित्तेऽस्ति त्रिलोचनः। समर्थनीयस्य समर्थनापेक्षस्यार्थस्य समर्थनं काव्यलिङ्गं नाम अलङ्कारः। हे मन्द मूढकन्दर्प त्वं जितोऽसि मम चित्ते त्रिलोचनः अस्ति इति। अत्र मदनजयस्य दुष्करत्वात् तत् जयोपन्यासः समर्थनमपेक्षते। स्वान्तःकरणे मदनदाहकत्रिलोचनसन्निधानप्रदर्शनेन तत् समर्थनं कृतमिति काव्यलिङ्गम्। मच्चित्तेऽस्ति त्रिलोचनः इत्यत्र वाक्यार्थहेतुः। एवं सामान्यरूपेण अलङ्काराणां लक्षणम् उदाहरणं च पठितवन्तः। अग्रे काव्यप्रकाशानुसृत्य साहित्यदर्पणानुसृत्य सर्वं पठामः। धन्यवादः।